ം പരമസുഖദം കേലം ജ്ഞാനമൂർത്തിഗനസദം തലക്ഷ്യം एकं नित्यं विमलमचलं साक्षिभूतं। भावातीतं त्रिगुणरहितं तं नमामि सद्गुरुम् मास्टरः यदा डाक्टर् सर्कारस्य गृहम् आगतवान् तदा सः स्वस्य द्वित्रस्नेहितैः साकं सल्लापं करोति स्म यत् तत् तेन दृष्टम् डाक्टर् सर्कारः मास्टरम् तव विषये एव इदानीं कतिपयनिमेषेभ्यः पूर्वं वदन्नासं। दशवादने आगच्छामि इति त्वया उक्तमासीत् सार्धैकघण्टातः तव प्रतीक्षायामेव अस्मि त्वया इतोपि न आगतम् इत्यतः तस्य परमहंसस्य किमपि अभवद्वा इति चिन्तयन्नासम् एकं स्नेहितं त्वं तद्गीतं गाय स्नेहितः गायन्नस्ति हेदयामय मम नाथ यदि मम मनः इति मधुपः तव चरणसरोजे मग्नं न भवति तर्हि मम जीवने किं सुखं भवति यदि त्वां परमरत्नम् उपेक्ष्य अन्यमगणितधनराशिं स्थापयामि तर्हि किं वा सुखं लभेय सुकुमारकुमारस्य मुखे यदि तव प्रेम न दृश्यते तर्हि तदपि द्रष्टुं न इच्छामि शशाङ्कप्रकाशः अपि तमोमयः दृश्यते मया, मया। यदि मम हृदयाकाशे तव प्रेमचन्द्रस्य उदयः न जातः पत्न्याः पवित्रप्रेम अपि भवति मलिनतामयं यदि तत्प्रेमकनके तव कनकेतव न निविष्टः नाथ मोहवशाद्वा प्रमादवशाद्वा तव विषये यदा संशयः घटते तदा मयि वेदनावत भवति वेदना नाथ अन्यत् किंवा वदानि केवलमिदं वदामि मम हृदयरत्नं त्वमेव मम आनन्दनिलयः त्वमेव इति डाक्टर् सर्कारः मास्टरम् एतदुत्तमं गीतं कियत् सम्यगस्ति किल मास्टरः आम् भृशं सम्यगस्ति अनेन भगवतः अनन्ततायाः स्फुरणं मनसि भवति